कदाचित् गोपालान् विहितमख संभारविभवान् निरीक्ष्य त्वं शौरे मघवमदम् उद्वंसितुमनाः विजानन्नपि एतान् विनयमृदु नन्दादिपशुपान् अप्रच्छः को वायं जनक भवतामुद्यम इति भभाषे नन्दस्त्वां सुतननो विधेयो मघवतो मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवी नृणां वर्षायत्तं निखिलम् उपजीव्यं महितले विशेषात् अस्माकं तृणसलिलजीवाः हि पशवः इति श्रुत्वा वाचं पितुरै भवानाः सरसं दिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचिता महारण्ये वृक्षाः किमिव बलिम् इन्द्राय ददते इदं तावत् सत्यं यदिह पशवो नः कुलधनं तदा जीव्यायासौ बलिः अचल भर्त्रे समुचितः सुरेभ्यो अपि उत्कृष्टाः ननु धरणिदेवाः क्षितितले ततस्ते अपि आराध्या इति जगदि तत्त्वं निजजनान् भवद्वाचं श्रुत्वा बहुमतियुताः ते अपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमदरुच्चैः क्षितिव्रते यधुप्रादक्षिण्यं शुभ्रशमनमनात् आदरयुताः त्वमाधशैलात्मा बलिम् अखिलम् अभिः अपुरतः अवोचश्चैवं तान् किमिह वितथं मे निगदितं गिरीन्द्रो नन्वेष स्वबलिम् उपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्ता इत्युक्ताः जयशुः अखिलाः गोकुलजुषः परिप्रीतायाताः खलु भवदुपेताः प्रजजुषो व्रजं यावत् निजमकविभङ्गं निशमयन् भवन्तं जानन् अपि अधिकरजसा आक्रान्तहृदयो न सेहे देवेन्द्रः त्वदुपरिचितात् आत्मोन्नतिरपि मनुष्यत्वं यातो मधुभिदपि देवेषु अविनयं विदत्ते चेत् नष्टः त्रिदशसदसां कोऽपि महिमा ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं स किल मघवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदान् अम्बरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयम् अभ्रभगमनः प्रतस्ते अन्यैः अन्तर्दहनमरुदादैः विहसितो भवन्मायानैवः त्रिभुवनपते मोहयतिकम् सुरेन्द्रः क्रुद्धश्चेत् द्विजकरुणया शैलकृपया अपि अनातङ्कोऽस्माकं
नियत इति विश्वास्य पशुपान् अहो किं नायातो गिरिबिदति संचिन्त्य निवसन् मरुद्गेहादीश प्रणुथ मुरवैरिन्न मम गदां नारायण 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 श्रीकृष्णार्पणमस्तु।